वेदाक्षरसमाम्नायमधिकं महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिकारं पतञ्जलिं वैयाकरणसिद्धान्तकौमुदीयं विरक्षते। इदानीं स्त्रीप्रत्ययप्रकरणे भस्त्रैषाजाज्ञाद्वा स्वानञ् पूर्वाणामपि इति सूत्रस्य विवरणं चलति। तत्र एते शब्दाः तत्र किञ्चित् विवरणं कृतं मया। येषामत इत्वा स्यात् इति उक्तं। भस्त्रा एषा अजा ज्ञा द्वा स्व येषां षण्णां द्वन्द्वः तत्र तत्र लुप्तषष्ठीकं पदम् इति उक्तम्। लुप्तषष्ठीकं पदम् इत्यनेन एतेषाम् इत्यर्थः लभ्यते। भस्त्रैषा जाज्ञा द्वा स्वानाम् इति अर्थः लभ्यते। तदेव स्वा इति अन्तं लुप्तषष्ठीकं पदम् इति उक्तम्। एतेषाम् इत्यर्थः येषाम्। तर्हि येषाम् इति भस्त्रादीनाम् इत्यर्थः। येषाम् अतः इत् वा स्यात्। एतेषाम् अकारस्य इकारादेशः विकल्पेन स्यात् इत्यर्थः। तदन्तविधिनैव सिद्धे नञ्पूर्वाणामपि इति स्पष्टार्थम्। तत्र तदन्तविधि तस्मिन् विषये चर्चा कृता अस्माभिः। तदन्तविधिनैव सिद्धे नञ्पूर्वाणामपि इति स्पष्टार्थम्। स्पष्टतः कारण प्रत्ययग्रहणे तस्य च तदन्तस्य च इति अत्र अस्ति। तर्हि तेन अत्र न क्षम्यताम्, अत्र अधिकारः अस्ति खलु। अङ्गाधिकारः अस्ति। अङ्गाधिकारे पदाङ्गाधिकारे तस्य च तदन्तस्य च इति तत्र नियमः अस्ति इति कृत्वा तत्र किं भवति, तत्र स्वयमेव तदन्तविधि भवति। तर्हि पुनः नञ्पूर्वाणामपि इति किमर्थम् इति प्रश्नः। कारण नञ् भवति चेदपि तदन्तः एव भवति। अर्थात् भस्त्रापि भवति, निर्भस्त्रा अभस्त्रा भवतु, अजा भवति अनजा भवतु, अथवा एवम् अद्वा भवतु। तर्हि तत्र सर्वत्र तदन्तविधिः तु भवत्येव, तस्य तदन्तस्य च। तर्हि पुनः नञ् भवति चेदपि एषा विधिः तु भवत्येव। तर्हि किमर्थं पुनः इति प्रश्ने सति तस्य उत्तरमुक्तं तदन्तविधिनैव सिद्धे नञ्पूर्वाणामपि इति स्पष्टार्थम्। तत्र स्पष्टतायै तद् दत्तम् इति आचार्यः तत्र कथयति। नञ्पूर्वाणामपि इति तत्र स्पष्टतार्थम् इति तत्र उक्तम्। एतावत्पर्यन्तं वयं तत्र चर्चां कृतवन्तः। तदनन्तरं तत्र भस्त्रा इति शब्दः अस्ति, तस्य ग्रहणविषये प्रतिपादयति। भस्त्राग्रहणम् उपसर्जनार्थम् इति तत्र उक्तम्। भस्त्राग्रहणम् उपसर्जनार्थम् इति तत्
तस्मिन् विषये किञ्चित् चर्चा करणीया अस्ति। तत्र एवमस्ति, भस्त्रा इति शब्दः अस्ति। तत्र भस्त्रा इति शब्दः तस्य वस्तुतः अस्मिन् सूत्रे यदि ग्रहणं न करोति चेदपि अग्रिमं सूत्रमस्ति अभाषितपुंस्कात् इति एकं सूत्रमस्ति। तेन सूत्रेण किं भवितुमर्हति? भस्त्रा इत्यस्य इत्वविकल्पः अग्रिमसूत्रेणापि भवितुमर्हति। तत्र एकक्षणम्। तस्मिन् सन्दर्भे अस्माकं चर्चा गतसप्ताहे चलति स्म। तत्र एवमस्ति, अभाषितपुंस्कात् इति अग्रे अस्ति। तर्हि तेन इदानीं तत् सूत्रम् अग्रिमं सूत्रमस्ति सत्वरम् एतस्य अग्रे अस्ति। एकक्षणम्। एतत् सूत्रमस्ति अभाषितपुंस्काच्च इति सूत्रमस्ति। तर्हि एतेन सूत्रेण अपि भस्त्रा इति शब्दस्य इत्वविकल्पः भवति। तर्हि अत्र योजनस्य आवश्यकता नास्ति इति विषयः। भाषितपुंस्कम् इति शब्दः अत्र प्रयुक्तः अस्ति। तत्र तस्मिन् विषये किञ्चित् वक्तव्यम् अस्ति। तदनन्तरं वयम् अग्रे गच्छामः। तत्र भाषितः पुमान् यस्मिन् इति तत्र विग्रहवाक्यमस्ति। भाषितः पुमान् यस्मिन् इति तत्र विग्रहवाक्यमस्ति। यस्मिन् सः इति भाषितपुंस्कः इति भवति। तत्र एवमस्ति, केषाञ्चन शब्दानाम् एवं प्रयोगः भवति, तेषां यदा एकमेव प्रवृत्तिनिमित्तं भवति, परन्तु एकाधिक लिङ्गेषु तस्य प्रवृत्तिः भवति। प्रवृत्तिनिमित्तम् एकमेव भवति। प्रवृत्तिनिमित्तविषये यदा वयं गतदिवसे कारकप्रकरणे पठितवन्तः, यदा प्रातिपदिकार्थविषयान् उक्तवान् आसम्। प्रवृत्तिनिमित्तम् इति प्रातिपदिकार्थः। प्रथमाविभक्तेः एकं निमित्तं भवति प्रवृत्तिनिमित्तम् इति। तत्र किमस्ति? यन्निमित्तम् उपादाय पुंसि शब्द प्रवर्तते, क्लीबवृत्तौ तदेव स्यात्, उक्तपुंस्कं तदुच्यते इति एका कारिका अस्ति। किमस्ति? यन्निमित्तम् उपादाय पुंसि शब्द प्रवर्तते, क्लीबप्रवृत्तौ तदेव स्यात्, उक्तपुंस्कं तदुच्यते इति। अर्थात् एकः शब्दः एकस्मिन्नेव अर्थे अथवा एकमेवं प्रवृत्तिनिमित्तम् आधारीकृत्य पुल्लिङ्गेऽपि भवति, नपुंसकलिङ्गेऽपि भवति, तर्हि सः शब्दः भाषितपुंस्कः इति उच्यते। एतस्मिन् विषये समासप्रकरणे, अजन्ता नपुंसकलिङ्गप्रकरणे, हलन्त नपुंसकलिङ्गप्रकरणे इति मन्ये कुत्रचित् अस्ति, सर्वत्र विवरणम् अस्ति। तत्र पुनः यदा उपसर्जनशब्दाः भवन्ति, विशेषणीभूताः भवन्ति, तेषामपि एवं भाषितपुंस्कं भवति। यदा विशेषतया यत्र विशेषणरूपेण ये भवन्ति, तेषाम् एकमेव प्रवृत्तिनिमित्तं भवति, त्रिषु लिङ्गेषु अपि प्रयुज्यते। यदा बहुव्रीहिसमासः इत्यादिकं वयं जानीमः। तत्रापि प्रवृत्तिनिमित्तम् एकं भवति,
परन्तु शब्दस्य प्रयोगः त्रिषु लिङ्गेषु भवति। तदपि तत्रापि भाषितपुंस्कत्वं भवति। एवं भस्त्रा इति शब्दः वस्तुतः भाषितपुंस्कं नास्ति। भस्त्रा इति शब्दस्य केवलं स्त्रीलिङ्गे एव प्रयोगः अस्ति, तस्य भाषितपुंस्कत्वं नास्ति। भाषितपुंस्कत्वं नास्ति इति कृत्वा, कारणं तस्य यदि पुल्लिङ्गे वा नपुंसकलिङ्गे एकं प्रवृत्तिनिमित्तं कृत्वा यदि भवति तर्हि तत्र किं भवति, भाषितपुंस्कत्वं भवति। भस्त्रा इति शब्दः स्त्रीलिङ्गे अस्ति, तस्य भाषितपुंस्कत्वं नास्ति। तेन कारणेन अभाषितपुंस्काच्च इति अग्रिमं सूत्रमस्ति, तेन सूत्रेणैव भस्त्रा इति शब्दात् इत्थविकल्पः तु भवति अग्रिमेण सूत्रेण। तर्हि अग्रिमेण सूत्रेण यत् प्राप्तुमर्हति तर्हि अस्मिन् सूत्रे भस्त्रा इति शब्दस्य ग्रहणस्य का आवश्यकता अस्ति इति प्रश्नः। विषयः ज्ञातः स्यात्। इदानीम् अग्रिमेण सूत्रेण भस्त्रा इति शब्दस्य यदा अस्मिन् सूत्रे उक्त इत्थविकल्पः अग्रिमसूत्रेण प्राप्नोति तर्हि अस्मिन् सूत्रे अस्य शब्दस्य प्रयोगेण कः लाभः, तेन तद् वस्तुतः व्यर्थमस्ति खलु इति प्रश्नः। तर्हि तस्य उत्तरमस्ति, तत्र दत्तमस्ति भस्त्राग्रहणम् उपसर्जनार्थम् इति अस्ति। तत्र भस्त्राग्रहणम् उपसर्जनार्थम् इति तत्र विवरणं दत्तमस्ति। तत्र एवमस्ति, भस्त्राग्रहणम् इति तत्र भस्त्राशब्दस्य ग्रहणम् उपसर्जनार्थम् इति अस्ति। यदा उपसर्जनं नाम किं भवितुमर्हति, उपसर्जनं नाम अर्थान्तरे प्रयुज्यते, शब्दः सः परन्तु अर्थान्तरे प्रयुज्यते, अथवा विशेषणम्, एतद्द्वयमपि किं भवति, उपसर्जनम् इत्युच्यते। उपसर्जनसंज्ञा अस्ति, सा भिन्ना। यदा समासप्रकरणं वयं पठामः तत्र उपसर्जनसंज्ञा भवति, सा भिन्नः विषयः। सामान्यतः उपसर्जनम् इति अत्र उच्यते, तस्य आशयः एकं तु विशेषणं भवति, तद् उपसर्जनं भवति, अर्थान्तरे प्रयोगः भवति, अर्थान्तरः, तत् उपसर्जनं भवति। तत्र एवमस्ति, यदा उपसर्जनस्य यदा विधि भवति, विधौ तत्र किं भवति, उपसर्जनस्य तत्र ग्रहणं न भवति। सामान्यतः उपसर्जनस्य ग्रहणं न भवति। विधि यस्य अर्थान्तरे प्रयुज्यते चेत् न भवति। तर्हि तदर्थं तत्र उपसर्जनस्यापि ग्रहणं भवेत्। भस्त्रा इति ग्रहणम् उपसर्जनार्थम् इति उक्तं। तेन किं भवति, यत्र भस्त्रा शब्दस्य प्रयोगः यदि साक्षात् भवति, उपसर्जनं न भवति, तर्हि अग्रिमसूत्रेण भवति। परन्तु यत्र उपसर्जनरूपेण भवति तर्हि तत्रापि अयं विधिः भवेत् इति कृत्वा तत्र भस्त्राशग्रहणस्य ग्रहणं कृतमस्ति। तेन किं भवति इत्युक्ते, यदा भस्त्रशब्दादिव यदा निर्गताः अथवा निर्गतः अथवा निर्गतम् इत्यादिषु अर्थेषु निरादयः क्रान्ताद्यर्थे पञ्चम्या इति तत्र वार्तिकमस्ति। तेन वार्तिकेण तत्र किं भवति, तत्र निर्भस्त्र इति शब्दः भवति। निर्भस्त्र इति भवति चेत् उदाहरणं वयम् अग्रे पश्यामः। तद् अन्तिमम् उदाहरणानि अन्तिमं दत्तानि सन्ति, तदा चर्चां कुर्मः। निर्भस्त्रका, निर्भस्त्रिका इति प्रयोगः अस्ति। तर्हि निर्भस्त्रका निर्भस्त्रिका इति प्रयोगः तत्र किं भवति, अयं भाषितपुंस्कमपि भवति। भाषितपुंस्कमपि भवति, कारणं तत्र निर्गतः निर्गता निर्गतम् इति तत्र त्रिषु लिङ्गेषु अपि तस्य प्रयोगः भवति। भाषितपुंस्कत्वमपि अस्ति तत्र। तर्हि अग्रिमसूत्रेण किं न भवति,
तत्र इत्थविकल्पः न भवति। यत्र बहुव्रीहि समासः, यत्र निरादयः क्रान्तादर्थे पंचम्या इति समासः यत्र भवति तत्र भाषितपुंस्कत्वं भवति। भाषितपुंस्कत्वं भवति चेत् अग्रिमसूत्रेण यत्र उपसर्जनत्वं भवति भाषितपुंस्कत्वं भवति तर्हि अग्रिमसूत्रेण तत्र किं न भवति, तत्र इत्थविकल्पः न भवति। तस्मात् अत्र निर्भस्त्रका निर्भस्त्रिका इत्यादि स्थानेषु भस्त्रशब्दाद् इत्थविकल्प प्राप्ति निमित्तम् अस्मिन् सूत्रे भस्त्रा इति शब्दस्य ग्रहणम् इति तस्य आशयः। भस्त्रा इति सूत्रस्य ग्रहणम् इति शब्दस्य ग्रहणं किमर्थं, यत्र उपसर्जनीभूतः भवति, यत्र अयं शब्दः उपसर्जनरूपेण भवति तस्यापि इत्थविकल्प प्राप्ति निमित्तम् अत्र सूत्रे कस्य शब्दस्य ग्रहणं, भस्त्र इति शब्दस्य ग्रहणम् इति तस्य आशयः। इति एकः विषयः चर्चितः। एषः विषयः तस्मिन् दिने आरब्धः आसीत् परन्तु पूर्णं न जातम् इति अहं तत् पूर्णं कृतवान् इदानीं। भस्त्राग्रहणम् उपसर्जनार्थम् इति। अन्यस्य तु उत्तरेण सूत्रेण सिद्धम् इति उक्तम्। अन्यस्य तु यदि भस्त्रा इति अनुपसर्जनं भवति, भस्त्रा इति अनुपसर्जनं भवति, अन्यस्य तु इत्युक्ते अनुपसर्जनस्य भस्त्रा शब्दस्य इति अर्थः। अन्यस्य तु उत्तरेण सूत्रेण सिद्धम् इति, अर्थात् अग्रिमं सूत्रमस्ति अभाषितपुंस्काच्च इति सूत्रेण तत्र इत्थविकल्पः भवति। अन्यस्य इत्युक्ते अनुपसर्जनस्य भस्त्रा शब्दस्य इति तस्य आशयः। इति तत्र एतावदुक्त्वा भस्त्राग्रहणम् उपसर्जनार्थम् अन्यस्य तु उत्तरेण सूत्रेण सिद्धम्। अन्यस्य इति केवलं भस्त्रा शब्दस्य अनुपसर्जनस्य भस्त्रा शब्दस्य। तत्र विवरणं करोति पुनः अग्रे एकैक शब्दस्य प्रयोजनं प्रतिपादयति। तत्र सूत्रे प्रयुक्तानां शब्दानां तत्र कथं प्रवृत्तिः इति दर्शयति। एषा द्वा एतयोस्तु सपूर्वयोः न इत्थम्। भस्त्राग्रहणम् अन्यस्य तु उत्तरेण सूत्रेण इति अभवत्। इदानीम् अग्रिमं वाक्यं पश्यामः। एषा द्वा एतयोस्तु सपूर्वयोः न इत्थम् अन्तर्वर्तिनीं विभक्तिम् आश्रित्य असुपः इति प्रतिषेधात्। वयं जानीमः अस्माकं तत्र निमित्तम् एवमस्ति, आप परे स्यात् सः आप सुपः परे न स्यात् इति नियमः। असुपः इति अस्ति। असुपः इति अनुवृत्ति प्रत्ययस्थात् कात् पूर्वस्य इताप्यसुपः इति सूत्रात् असुपः इति अत्र अनुवृत्ति अस्ति। असुपः इति प्रयोगेन एवं भवति, आप परे परन्तु सः आप सुपः परे न स्यात् इति अस्ति। तर्हि तत्र एषा द्वा इति शब्दद्वयं तत्र दत्तमस्ति, परन्तु एतयोः द्वयोः तत्र सपूर्वयोः न इत्थम्। सपूर्वयोः इत्युक्ते यदि तस्य पूर्वं किमपि भवति, कोऽपि शब्दः भवति, समासः यदा भवति तत्र तु इत्थं न भवति। तत्र तु इत्थं न भवति। जानीमः न वयं, कारणम् असुपः समासः सपूर्वत्वं भवति चेत् समासः अस्ति खलु, सपूर्वत्वं भवति चेत् समासः भवति। तर्हि तत्र किं भवति, अन्तर्वर्तिनीं विभक्तिम् आश्रित्य असुपः इति प्रतिषेधात्। तत्र यदा तत्र उदाहरणाय तत्र दत्तमस्ति परम अनेशका इति अस्ति। अनेशका इत्यत्र अथवा परमेशका इत्यत्र किं भवति, तत्र सपूर्वता अस्ति, पूर्वशब्दः अस्ति, तत्र पूर्वम् अस्ति। तर्हि अत्र विभक्तिः अस्ति, तस्य अन्तः विभक्तिः अस्ति, असुपः इति प्रतिषेधः अस्ति खलु। तर्हि तत्र किं भवति,
एवमस्ति। तस्य उदाहरणानि वयम् अनन्तरं पश्यामः। केवलम् इदानीम् एतेषां तत्र एतेषु शब्देषु अन्तर्वर्तिनी विभक्ति भवति। परमा च असौ एषका, न एषका अनेषका इत्यादिषु किं भवति, तत्र विभक्ति अस्ति, विभक्ति अस्ति। तर्हि विभक्ति अस्ति इति कृत्वा विभक्तेः परे पुनः टापु प्रत्ययः भवति। टापु प्रत्ययः भवति इति कृत्वा तत्र किं न भवति, तत्र प्रतिषेधः भवति। तत्र प्रतिषेधः भवति। कीदृशप्रतिषेधः भवति, असुपः इति प्रतिषेधः भवति। असुपः इति प्रतिषेधः भवति इति कृत्वा तत्र सपूर्वयोः इत्थं न भवति। सपूर्वयोः इत्थं न भवति। सपूर्वयोः इत्युक्ते यदा एषा द्वा इति, यदा अनेषका, परमेषका, अद्वके, परमद्वगे इत्यादि उदाहरणानि तस्य कृते दत्तानि सन्ति। तत्र इत्थं न भवति। किमर्थम्, असुपः इति प्रतिषेधात्। अन्यस्य तु क्षम्यताम्, एता एषा द्वा एतयोस्तु सपूर्वयोस्तु तत्र तत्र एवम् एतादृशप्रयोगाः भवन्ति, तत्र प्रतिषेधः भवति। तत्र पूर्वपदसहितयोरिदं पाक्षिकमित्वं न, अत्र पाक्षिकमित्वमपि न भवति। तत्र किमर्थम् इत्युक्ते अत्र भवति वा इति प्रश्नः। सपूर्वयोः इत्थं भवति वा न वा इति प्रश्नः। तर्हि तत्र द्वयोः सपूर्वयोः इत्थं न भवति। किमर्थम् इत्युक्ते अन्तर्वर्तिनीं विभक्तिम् आश्रित्य असुपः इति प्रतिषेधात्। तस्मात् तत्र इत्थं न भवति। अनेषका, परमैषका, अद्वके, परमद्वगे इत्यादि तत्र शब्दाः भवन्ति इति तत्र एतद् विवरणं कृतम्। तदनन्तरं पुनः अग्रे गच्छति। एतावद् विवरणं कृत्वा अग्रे वयं गच्छामः। इदानीं पुनः तर्हि भस्त्रा इति शब्दस्य प्रयोजनम् उक्तम्, एषा द्वा इति द्वयोः शब्दयोः विषये उक्तम्। तदनन्तरं पुनः अग्रिमः शब्दः स्व इति शब्दस्य ग्रहणविषये प्रतिपादयति। स्वशब्दस्य वस्तुतः भवन्तः जानन्ति, स्वमज्ञादिधनाख्यायाम् इति तत्र भवन्तः पठितवन्तः स्युः इति अहं चिन्तयामि। कुत्र, यदा अजन्तपुल्लिङ्गप्रकरणे तत्र एवमस्ति, स्व इति शब्दः अस्ति। स्वशब्दस्य कति अर्थाः भवन्ति, चत्वारः अर्थाः सन्ति। तत्र किं किम् अस्ति, आत्मा, आत्मीय, अनन्तरं ज्ञाति, बन्धुबान्धवाः, तदनन्तरं पुनः किमस्ति, धनं, धनम् इति एतेषु अर्थेषु कस्य प्रयोगः भवति, स्व इति शब्दस्य प्रयोगः भवति। स्वशब्दस्य प्रयोगः भवति। तत्र एक गणसूत्रेणापि तत् प्रतिपादितमस्ति, स्वमज्ञादिधनाख्यायाम् इति। तद्विहाय तत्र इतोपि एकं पाणिनीयं सूत्रमपि अस्ति, स्वमज्ञादिधनाख्यायाम् इति। ज्ञाति धन अन्यवाचिनः स्वशब्दस्य वा प्राप्ता संज्ञा सा जसि वा स्यात् इति एकमस्ति। अर्थात् तत्र किमस्ति, कस्मिन् कस्मिन् अर्थे स्वशब्दस्य सर्वनाम संज्ञा अस्ति, आत्मा, अनन्तरम् आत्मीय, आत्मीय इति अर्थद्वये तत्र स्वशब्दस्य किमस्ति, सर्वनामत्वम् अस्ति, सर्वनामत्वम् अस्ति इति। स्वमज्ञादिधनाख्यायाम् इति तत्र गणसूत्रेण तत् प्रतिपादितमस्ति, स्वमज्ञादिधनाख्यायाम् इति। तर्हि स्वशब्दः अर्थद्वये तत्र किं भवति, सर्वनाम किम्, आत्मा इति, अनन्तरं तत्र आत्मीय इति अर्थद्वये तत्र किं भवति, सर्वनामसंज्ञा भवति। तर्हि सर्वनामसंज्ञा भवति इति स्वशब्दस्य। पुनः लिङ्गविषयेपि किञ्चित् वक्तव्यमस्ति तत्र। स्वशब्दस्य आत्मा, अनन्तरं ज्ञाति, एतेषु अर्थेषु पुल्लिङ्गे प्रयोगः भवति। स्व अज्ञातौ आत्मनि इति। धनार्थे पुल्लिङ्गे नपुंसकलिङ्गे च प्रयोगः भवति।
स्वो अस्त्रियां धने इति अस्ति। आत्मीया इति अर्थे त्रिषु लिंगेषु प्रयोगः भवति। त्रिषु आत्मीये इति अस्ति। त्रिषु आत्मीये इति अस्ति। तदपि भवद्भिः ज्ञातव्यमस्ति। तत्र एवमस्ति, स्वशब्दस्य किञ्चित् अत्र विवरणं करणीयमस्ति। एकक्षणम्। स्वशब्दग्रहणं संज्ञोपसर्जनार्थम् इति तत्र उक्तमस्ति। अर्थात् अत्र त्रिषु लिङ्गेषु प्रयोगः भवति। अत्रत्य ग्रहणमस्ति आत्मीय अर्थवाची स्वशब्दस्य ग्रहणमस्ति। अत्र अस्मिन् प्रकरणे स्वशब्दः कस्मिन् अर्थे प्रयुक्तः अस्ति? तत्र आत्मीय अर्थे प्रयुक्तः अस्ति। अन्यत्र तु स्त्रीलिङ्गविषयः तु न भवति। अन्यथा अथवा स्वाशब्दः कस्यापि संज्ञा भवितुम् अर्हति। तर्हि अत्र स्वशब्दस्य ग्रहणं संज्ञोपसर्जनार्थम् इति उक्तम्। तत्र किमस्ति? सर्वनामसंज्ञाविधायकसूत्रमस्ति। तत्र अज्ञाति अनन्तरं धनं, धनवाची, तत्र सर्वनामसंज्ञा न भवति इति उक्तम्। केवलम् आत्मीयवाची अस्ति। तत्रैव वस्तुतः किं भवति? अनुपसर्जनमस्ति। संज्ञो अन्यथा किं भवति? तत्र सर्वनामसंज्ञा तु न भवति खलु। किं भवति? संज्ञोपसर्जनीभूतास्तु न सर्वादयः इति तत्र नियमः अस्ति। संज्ञोपसर्जनीभूतानां तत्र सर्वनाम एतत् न भवति। तर्हि एतादृश्याम् अवस्थायां तत्र स्वशब्दस्य सर्वनामसंज्ञा भवति। स्वशब्दस्य सर्वनामसंज्ञा भवति। तेन किं भवति? अगच् भवति, टाप् भवति। अगच् भवति, टाप् भवति। तर्हि तत्र स्वका इति भवति। अनन्तरं यत्र संज्ञारूपेण स्वशब्दः भवति तस्यापि ग्रहणं भवति। उपसर्जनस्यापि ग्रहणं भवति स्वशब्दस्य। तर्हि स्वशब्दस्य ग्रहणं संज्ञोपसर्जनार्थम् इति अस्ति। तस्मिन् विषये अग्रे वयम् उदाहरणे चर्चां कुर्मः। अत्र स्वशब्दस्य ग्रहणं तत्र कस्मिन् विषये अस्ति इति संज्ञार्थे तत्र विधिनिमित्तं विकल्पनिमित्तम् अस्ति। अनन्तरम् उपसर्जनार्थं च उपसर्जननिमित्तमपि तत्र स्वशब्दस्य ग्रहणमस्ति इति। तस्य उदाहरणे अग्रे स्विका, स्वका इत्यादि उदाहरणानि वयं तत्र चर्चां कुर्मः। तस्मिन् सन्दर्भे वयं तस्मिन् विषये विवरणं कुर्मः। तत्र एवमस्ति, अस्मिन् सूत्रे आतः स्थाने इति अस्ति। तद् केवलं स्वशब्दस्य आतः विशेषणम् इति उक्तमस्ति। तत्र एकः यदा अत्र वयं पूर्वम् आतः स्थाने यः अकारः भवति, आतः स्थाने यः अकारः भवति तस्य आकारस्य स्थाने यः अकारः तत्र उदीचमातः इति सूत्रात् तत्र आतः स्थाने इति अनुवर्तते। आतः स्थाने इति अनुवर्तते उदीचमातः इति। तत् केवलं स्वशब्दस्य अकारस्य एव विशेषणं भवति, अन्येषां न। तद् महत्त्वपूर्णम् अस्ति। तद् सर्वशब्दानां कृते अयं विषयः न भवति। आतः स्थाने यः अकारः इति तद् केवलं स्वशब्दस्य आतः विशेषणम् अस्ति। केवलं स्वशब्दस्य कृते अस्ति। उदीचमातः इति वयम् आतः इति अनुवर्तिं कुर्मः। तद् कस्य कृते? केवलं स्वशब्दस्य कृते। किमर्थमिति वदति? तत्र स्वशब्दस्य कृते भवति आस्थानिक इत्थविकल्पः भवति स्वशब्दस्य। कारणं तत्रैव अयं विषयः सम्भवति, अन्यत्र न भवति। स्वा इति भवति। तत्र स्वा इति भवति चेत्
तत्र टापु भवति, अगच्छु भवति, टापु भवति, स्वका इति रूपं भवति। तत्र स्वा इति भवति, स्वा इति शब्दात् अगच्छु भवति। तर्हि एतत् सर्वं तत्र भवति एकत्र। अन्यत्र तु टापु भूत्वा तत्र अगच्छु भवति, टापु भवति, तर्हि तत्र आतः स्थानत्वं प्राप्नोति। तत्र आतत्वं प्राप्नोति इति कृत्वा आतः स्थाने यः अकारः भवति तस्य तत्र किं भवति, ह्रस्वः अकारः भवति। अन्यत्र तु न भवति। केवलं स्व इत्यत्रैव आतः स्थाने यः अकारः इति अकारः भवति, अन्यत्र न भवति। किमर्थं तदपि वदामि अहं। तत्र द्वा एषा इति शब्दद्वयम् अस्ति। द्वा एषा इति शब्दद्वयम्। तत्र तु द्वा एषा इत्यत्र तत्र किं न भवति, आतः स्थाने इत्यनेन सम्बन्धः नास्ति। तत्रत्य अकारः किं भवति, द्वा एषा इति सर्वनामसंज्ञा अस्ति। सर्वनामसंज्ञा अस्ति इति कृत्वा तत्र क न भवति, अकच् भवति। का न भवति, तत्र अकच् भवति। अकच् भवति इति कारणेन तत्र यः अकारः भवति सः कीदृशः अकारः भवति, अकच् इत्यस्य ह्रस्वः अकारः भवति। द्वा एषा इत्यत्र अगच् इत्यस्य अकारः भवति। सः अकारः कीदृशः अकारः नास्ति, आतः स्थाने अकारः नास्ति। स्व इत्यत्र भवति। स्व इत्यत्र आत्मीयार्थे स्व शब्दस्य त्रिषु लिङ्गेषु प्रयोगः भवति। तेन कारणेन तत्र स्व इत्यस्य स्थाने पुनः स्वार्थे कप्रत्ययः भवति चेत् स्वाक, तस्य केणः इति सूत्रेण ह्रस्वे स्वक इति भवति। भवति खलु, स्वक इति रूपं भवति। वयं जानीमः स्वा इति टापन्तशब्दः, तस्मात् स्वार्थे कप्रत्ययः, केणः इति सूत्रेण ह्रस्वः। एवं भवति खलु। एकवारं दर्शयामि अहम्। एतत् सर्वम् उदाहरणद्वारा तत्र भवति। स्वा इति भवति टापन्तशब्दः। स्वा इति शब्दात् स्वार्थे कप्रत्ययः, केणः इति सूत्रेण तत्र किं भवति, ह्रस्वः। तर्हि स्वक इति शब्दः भवति। अत्र यः अकारः भवति सः अकारः आतः स्थाने अस्ति। इदानीं वयम् एतत् पश्यामः। एषक इत्यत्र तथा नास्ति। एषक इत्यत्र वा द्वक इत्यत्र वा यः अकारः श्रूयते सः अकारः कीदृशः अकारः अस्ति, अकच् इत्यस्य अकारः अस्ति। अकच् प्रत्ययः सर्वनामसंज्ञा अस्ति खलु। अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति अकच् प्रत्ययः। तर्हि तत्र तु आतः स्थाने अकारस्य सम्भव एव नास्ति। आतः स्थाने तदेव उक्तं, न तु द्वैषयोः असम्भवात् इति उक्तम्। असम्भवात् इत्युक्ते कः अर्थः, आतः स्थाने अकारः इति तत्र सम्भव एव नास्ति। सम्भव एव नास्ति, कारणं तत्र अकच् प्रत्ययः भवति। तत्र टाप् साक्षात् न भवति, अकच् प्रत्ययः भवति। अकच् प्रत्ययः भवति इति कृत्वा तत्र किं नास्ति, द्वा अनन्तरम् एषा इत्यस्मात् आतः स्थाने अकारः इत्यस्य सम्भव एव नास्ति। अनन्तरम् अन्येषां शब्दानाम् इतोपि अन्ये शब्दाः तत्र भवन्ति। इतोपि अन्येषां शब्दानां यदा के शब्दाः तत्र भवन्ति, भस्त्रा इति शब्दः अस्ति सूत्रे, अजा इति शब्दः अस्ति, ज्ञा इति शब्दः अस्ति। तत्र एतेषां शब्दानामपि तत्र तत्र किं भवति, एतेषां शब्दानामपि तत्र तत्र विशेषणरूपेण एतद् भवितुं नार्हति। किमर्थम् इत्युक्ते तत् कदापि व्यभिचरितं न भवति। इत्युक्ते तत्र तु कदापि अपरविषयः एव न आयाति। तत्र तु सर्वदा आतः स्थाने एव तत्र अकारः भवति। यदा आतः स्थाने न भवति चेदेव विशेषतया वक्तव्यं भवति। अत्र तु भस्त्रा, अजा
एतत्र सर्वत्र सर्वदा किं भवति? सर्वदा तत्र आकारस्य स्थाने एव भवति, अन्यत्र तु भवितुम् अर्हत्येव न। तर्हि व्यभिचारः एव नास्ति तत्र। यत्र व्यभिचारः एव नास्ति तस्यापि ग्रहणस्य आवश्यकता नास्ति। तत्र एवमस्ति, विशेषणस्य अर्थवत्वं कदा भवति? विशेषणं कदा अर्थवत् भवति? विशेषणं संभव व्यभिचाराभ्यां स्यात् विशेषणम् अर्थवत् इति नियमः। कथं नियमः? संभव व्यभिचाराभ्यां स्यात् विशेषणम् अर्थवत्। अरे यदा वयं वदामः किं, यदा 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 नीलः पटः इति वयं कदा वदामः? श्वेतः पटः अपि लोके वर्तते इति कृत्वा नीलः पटः इत्यस्य नीलत्वस्य विशेषणं सार्थकं भवति। यदि तद् काकः कृष्णः काकः इति वक्तव्यमस्ति वा? कारण लोके तस्य अर्थवत्वं नास्ति। कृष्णः काकः इति वक्तव्यं नास्ति। तत् केवलं लघु बालकानां कृते वक्तव्यं चेत् काकस्य वर्णः कृष्णः इति पाठयितुं शक्यते। अन्यथा कृष्णः इति काकस्य विशेषणरूपेण अर्थवत् नास्ति। कारण काकः सर्वदा कृष्णः एव, श्वेतकाकः तु नास्ति एव। तर्हि विशेषणस्य अर्थवत्वं नास्ति। अनन्तरं यत्र व्यभिचारः भवति, अर्थात् उक्तलक्षणात् अन्यत्र उक्तशब्दस्य तस्मात् अन्यत्रापि यदि प्रयोगः भवति चेत् व्यभिचारः भवति, तर्हि तत्र विशेषणम् आवश्यकं भवति। यदा अकारः, यदा भस्त्रा अजा इत्यादि शब्देषु अकारः आतः स्थाने अपि भवति, अन्यत्रापि भवति इति व्यभिचारः। यदि एवं भवति चेत् विशेषणम् अर्थवत्। तदपि नास्ति। तर्हि संभवोऽपि नास्ति, व्यभिचारोऽपि नास्ति। तर्हि तादृशस्थाने विशेषणम् अनर्थवत्, तस्य प्रयोजनं नास्ति। तेन कारणेन आतः स्थाने अकारः इति विशेषणं केवलं कस्य शब्दस्य कृते भवति? स्वशब्दस्य कृते एव भवति, न तु द्वा, येषा, भस्त्रा, अजा इत्यादि शब्दानां कृते न भवति। द्वेषयोः असंभवात् नापि अन्येषाम् अव्यभिचारात्। केवलं स्वशब्दः अनुपसर्जनम् आत्मीयवाची अगचरः। स्वशब्दः तु यत्र अनुपसर्जनं भवति स्वशब्दः, तस्य तु भवत्येव। यदा आत्मीयवाची भवति तस्य किं भवति? स्वशब्दः आत्मीयवाची भवति, तस्य किं भवति? सर्वनामसंज्ञा अस्ति। सर्वनामसंज्ञा अस्ति इति तत्र अव्यय सर्वनाम्नाम् अगच् प्राक्तेः इति तत्र अगच् अपि भवितुम् अर्हति। तर्हि तत्र अयम् इत्थविकल्पः न भवति। तत्र अयम् इत्थविकल्पः न भवति। तत्र तु तत्र अगचर्हः भवति। तर्हि तत्र मा भवतु इति कृत्वा सूत्रे कः शब्दः? स्वशब्दस्य आतः स्थाने, तत्र स्वशब्दस्य अगच् अपि भवितुम् अर्हति, अगच् अकारः अपि भवितुम् अर्हति, आतः स्थाने अकारः अपि भवितुम् अर्हति। कारण स्वा इति तापु भवति चेत् स्वक इति स्वार्थे कप्रत्ययः भवति चेत् आकारस्य स्थाने अकारः भवति। स्वा इत्यस्मात् अगच् प्रत्ययः भवति, स्व इत्यस्मात् अगच् प्रत्ययः भवति चेत् तत्र यः अकारः भवति सः आतः स्थाने नास्ति, अगच् प्रत्ययस्य अकारः भवति। तर्हि तत्र स्वक इत्यत्र उभयविध अकारः अपि भवितुम् अर्हति। आतः स्थाने अपि भवितुम् अर्हति, अगच् इत्यस्यापि अकारः भवितुम् अर्हति। इति विषयः इदानीं भवन्तः ज्ञातवन्तः इति मन्ये। केवलं स्वशब्दात् अगच् इत्यस्य अकारः अपि भवितुम् अर्हति, आतः इत्यस्य अकारः अपि भवितुम् अर्हति। अर्थात् अत्र उभयमपि अस्ति। तेन कारणेन तत्र विशेषणम् अर्थवत्। तत्र विशेषणम् अर्थवत् किमर्थं? तत्र अकारद्वयम् अस्ति।
यदा अहं पूर्वम् उक्तवान् यदा श्वेतः पटः अपि भवति नीलः पटः अपि भवति चेत् नीलः इति विशेषणस्य अर्थवत्वं भवति। एवमेवम् अत्रापि स्वशब्दात् ह्रस्वः अकारः उभयविधं भवितुमर्हति। एकं तु आतः स्थाने अकारः भवितुमर्हति, सर्वनामसंज्ञा भवति चेत् तत्र तु किं भवितुमर्हति, अघच् इति अकारः अपि भवितुमर्हति। तर्हि तत्र विशेषणं क्रियते, तत्र किम् आतः स्थाने इति। तत्र यस्मिन् स्वशब्दे आतः स्थाने अकारः भवति तस्मात् किं भवति, इत्वविकल्पः भवति। अनेन सूत्रेण इत्वविकल्पः भवति। अनन्तरम् अन्येषु अर्थेषु आत्मीय इति अर्थं विहाय स्वशब्दस्य अन्ये अर्थाः भवन्ति खलु। के अर्थाः सन्ति तत्र वयं पूर्वं चर्चां कृतवन्तः तस्मिन् विषये। के अर्थाः सन्ति तत्र, ज्ञाति इति अर्थः अस्ति, आत्मा इत्यर्थः अस्ति। उभयत्रापि स्त्रीलिङ्गः, स्त्रीलिङ्गं तु न भवति, उभयत्रापि पुल्लिङ्गे एव प्रयोगः। अनन्तरं धनम् इत्यर्थे पुल्लिङ्गे नपुंसकलिङ्गे च प्रयोगः। तर्हि अर्थान्तरे आत्मीय इति त्यक्त्वा अन्येषु अर्थेषु केषु केषु आत्मा, धनं, बन्धुबान्धवाः, ज्ञाति, एतेषु अर्थेषु स्त्रीलिङ्गे अस्य शब्दस्य प्रयोगः एव नास्ति। अस्य शब्दस्य प्रयोगः एव नास्ति। तदनन्तरं पुनः अग्रे तत्र एवमस्ति, नाप्यन्येषां तत्र स्वशब्दस्तु अनुपसर्जन आत्मीयवाची अकचरः अर्थान्तरे तु न स्त्री। सप्ञोपसर्जनीभूतः तु कप्रत्ययान्तत्वात् भवति उदाहरणम्। तर्हि अत्र उदाहरणं कस्य भवति, तर्हि अन्ततो गत्वा सप्ञोपसर्जनीभूतः, अर्थात् यः स्वशब्दः संज्ञारूपेण प्रयुज्यते, उपसर्जनीभूतरूपेण प्रयुज्यते, तत्र किं न भवति, तत्र यदा पश्यामः स्वा इति वयं तत्र कृतवन्तः न, स्वा इति वयं कृतवन्तः। अत्र पश्यतु, स्वा इति कस्यचित् संज्ञा, अथवा परमस्विका इति स्वा इत्यत्र कस्यचित् संज्ञा स्वा इति भवति। स्वा इत्यस्मात् तत्र टापु प्रत्ययान्तः शब्दः स्वा इति, तत्र स्वार्थे का भवति चेत् तत्र केणः इति सूत्रेण तत्र ह्रस्वः। तत्र भवन्तः किम् अकारं कम् अकारं प्राप्नुवन्ति, आकारस्य स्थाने अकारं प्राप्नोति, आकारस्य स्थाने अकारं प्राप्नोति। तेन कारणेन तत्र एतस्य सूत्रस्य उदाहरणं भवितुमर्हति, एतस्य सूत्रस्य उदाहरणम् एतद् भवितुमर्हति। तस्मादेव स्वशब्दः, स्वशब्दस्य ग्रहणं सप्ञोपसर्जनीभूतार्थम् इति उक्तम्। अर्थात् यत्र संज्ञा भवति अथवा यत्र उपसर्जनरूपेण भवति तत्र भवन्तः आतः स्थाने अकारं प्राप्नोति, आतः स्थाने अकारं प्राप्नोति। तत्र तादृश सप्ञोपसर्जनीभूतः स्वशब्दः एतस्य उदाहरणं भवितुमर्हति। कस्य उदाहरणं भवितुमर्हति, एतस्य सूत्रस्य उदाहरणं भवितुमर्हति। तदेव तत्र उक्तं। किमुक्तं पश्यतु, सप्ञोपसर्जनीभूतः तु स्वशब्दः, सप्ञोपसर्जनीभूतः स्वशब्दः तु कप्रत्ययान्तत्वात्, स्वार्थे क इति कप्रत्ययः भवति, कप्रत्ययः भवति। तेन कारणेन तत्र किं भवति, कप्रत्ययान्तत्वात् भवति उदाहरणम् इति। एवं च आत्मीयायां तत्र इत्वविकल्पः न भवति, आत्मीयायां तत्र स्विका इति रूपं भवति। तत्र परमस्विका, स्विका, परमस्विका इति नित्यमेव एत्वम् इति उक्तं। इदानीं वयम् एतावत्पर्यन्तम् एतस्य एकैकस्यापि शब्दस्य विषये किञ्चित् विशेषप्रतिपादनम् अभवत्। तत्र एकवारं पुनस्मरणं कुर्मः वयं। तत्र भस्त्राग्रहणं किमर्थम् इति उक्तम्, उपसर्जनार्थम् इति उक्तम्। अन्यस्य तु उत्तरेण सूत्रेण सिद्धम्। एषाद्वा एतयोस्तु
सपूर्वयोः न इत्वम् अन्तर्वर्तिनीं विभक्तिमाश्रित्य असुपः इति प्रतिषेधात् तदनन्तरं स्वशब्दस्य ग्रहणं सप्ञोपसर्जनीभूतार्थम् इति उक्तम्। इह हि आतः स्थाने इत्यनुवृत्तं स्वशब्दस्य आतः विशेषणं न तु द्वैषयोः असम्भवात् नापि अन्येषाम् अव्यभिचारात्। तत्र एकम् अडिशनल् अहं वाक्यम् उक्तवान्, भवन्तः तद् स्मरन्तु। किं वाक्यम् उक्तवान्? सम्भव व्यभिचाराभ्यां स्यात् विशेषणम् अर्थवत् इति अहम् उक्तवान्। तावत् स्मरणं कर्तव्यम् अत्र। एवं च आत्मीयायां स्विका इति उक्तम्। तत्र इदानीम् अस्माभिः एकैकस्य शब्दस्य पुनः तत्र एतत् पश्यामः उदाहरणं। तत्र स्विका परमस्विका इत्यत्र नित्यमेव एत्वम् इत्यपि उक्तं तत्र। इति स्विका परमस्विका इत्यत्र किमस्ति? तत्र स्व इत्यर्थे स्व आत्मीयार्थे सर्वनामसंज्ञा भवति न? आत्मीयार्थे सर्वनामसंज्ञा भवति। आत्मीयायां किमिति? आत्मीय इत्यत्र भवति। एवं तत्र तस्मात् तत्र तु किं भवति? आत्मीय इत्यत्र सर्वनामसंज्ञा भवति, अकच् भवति, आस्थानिक आकारः न भवति, तस्मात् अत्र इत्तो विकल्पः न भवति। तत्र तु नित्यं नित्यम् इत्थं भवति। स्विका अनन्तरं परमस्विका इति नित्यमेव इत्थम् इति उक्तम्। इदानीम् अस्य सूत्रस्य यदा तत्र सप्ञोपसर्जनीभूताः भस्त्रग्रहणं सप्ञोपसर्जनीभूतानां भूतार्थम् इति तत्र उक्तं खलु। उपसर्जनार्थं, क्षम्यतां, भस्त्राग्रहणम् उपसर्जनार्थम् इति उक्तमस्ति। तस्य उदाहरणमस्ति अत्र निर्भस्त्रका निर्भस्त्रिका इति तत्र उदाहरणम्। अत्र उपसर्जनम् अस्ति भस्त्राशब्दः। कथमस्ति तत्र उपसर्जनस्य इत्तो विकल्पस्य? तत्र वदति भस्त्रायाः निष्क्रान्ता। भस्त्रायाः, भस्त्र इति एक जलपात्रं, भवन्तः जानन्ति खलु, चर्मनिर्मित जलपात्रम् अस्ति। तत् वयं कुत्रापि इतः पूर्वं दृष्टवन्तः। अहं चिन्तयामि तद्धितप्रकरणे वा भस्त्राशब्दः आगतः अस्ति, तद्धितप्रकरणे वा कृत्प्रकरणे वा न स्मरामि। परन्तु भस्त्राशब्दस्य अर्थः एषः अस्ति। भस्त्र इति चर्मनिर्मित, यदा किं वदामः, जलपात्रं तद्भवति। एवं जलं स्थापयितुं चर्मणा निर्मित एवं भवति। तर्हि भस्त्रायाः निष्क्रान्ता इत्यर्थे निरादयः क्रान्ताद्यर्थे पञ्चम्या इति वार्तिकेन तत्र निर्भस्त्र इति शब्दः भवति। निर्भस्त्र शब्दः भवति। तत्र निर्भस्त्र इति शब्दः, तस्य उपसर्जनसंज्ञा अपि अस्ति। क्रान्ता इति अस्ति खलु, एकविभक्ति च पूर्वनिपाते। तत्र किं भवति? स्त्रीलिङ्गे निर्भस्त्रा इति भवति। निर्भस्त्रा इति भस्त्राशब्दः स्त्रीलिङ्गे एव अस्ति। तर्हि भस्त्रा इति शब्दः, एकक्षणं, समासोत्तरम् एवं शब्दः निष्पन्नः भवति। निर्भस्त्र, निर्भस्त्र इति मूलतः निर्भस्त्रा इति शब्दः अस्ति, परन्तु तस्य किं भवति? उपसर्जनसंज्ञा अस्ति इति कृत्वा तस्य गोस्त्रियोर् उपसर्जनस्य इति सूत्रेण तस्य ह्रस्वः भवति। तस्मात् अहं समासोत्तरभागमेव अत्र दर्शयामि, अन्यथा बहु समयः भवति एतस्य पृष्ठतः। केवलं भवन्तः जानन्तु अत्र भस्त्रशब्दः उपसर्जनम् अस्ति, तत्पूर्वोक्त उपसर्जनम् अस्ति। किम् उपसर्जनं? यदा तत्र अर्थान्तरे वा अथवा विशेषणरूपेण इति। अन्यत् निर्भस्त्र इति शब्दः, निर्भस्त्र इति प्रातिपदिकं। निर्भस्त्र इति मूलतः भस्त्र इति स्त्रीलिङ्गशब्दः।
परन्तु समास उत्तरं तद् निर्भस्त्र इति गोस्त्रियोरुपसर्जनस्य इति ह्रस्वः भवति। तस्मात् टाप् प्रत्ययः। तर्हि किं भवति? निर्भस्त्रा इति भवति। निर्भस्त्रा इति भवति। निर्भस्त्रा इति भवति। स्वार्थे कप् प्रत्ययः। स्वार्थे कप् प्रत्ययः। केणः इति सूत्रेण, केणः इति सूत्रेण अत्र ह्रस्वः। तर्हि अत्र किं भवति? निर्भस्त्रक इति भवति। तस्मात् पुनः टाप् प्रत्ययः। तर्हि तत्र निर्भस्त्रका इति भवति। अत्र पश्यतु, अत्र अस्माकं सूत्रं प्रवर्तते। कथं प्रवर्तते? अत्र भस्त्र शब्दः अस्ति, उपसर्जनीभूतः अस्ति, उपसर्जनीभूत भस्त्र शब्दः अस्ति। तस्य अकारस्य अत्र विकल्पेन इत्थं भवति। तत्र प्रत्ययस्थककारः अस्ति, प्रत्ययस्थककारात् पूर्वस्य भस्त्र शब्दस्य अकारस्य विकल्पेन तत्र इत्थं भवति। विकल्पेन इत्थं भवति चेत् तत्र किं रूपं भवति? निर्भस्त्रिका इति रूपं भवति। निर्भस्त्रिका इति भवति। ततः पुनः सुप्रत्यये तस्य लोपे निर्भस्त्रिका इत्यपि रूपं भवति। इत्व अभावपक्षे निर्भस्त्रका इत्यपि रूपं भवति। इति रूपद्वयं भवति। एतस्य रूपप्राप्तिनिमित्तमेव अत्र भस्त्रा शब्दः सूत्रे प्रयुक्तः। अत्र उपसर्जनीभूतः भस्त्रा शब्दः, उपसर्जनीभूतः भस्त्रा शब्दः। तस्मादपि तत्र किं भवेत्? एतदर्थम् अत्र प्रयोगः कृतः इति भस्त्राग्रहण उपसर्जनार्थम् इति। तेन उपसर्जनस्य अत्र किं किं भवति? निर्भस्त्रका इत्यपि रूपसिद्धिः भवति, निर्भस्त्रिका इत्यपि रूपसिद्धिः इति उदाहरणम् एतत्। अग्रे एतत् उदाहरणं समाप्य वयम् अग्रे गच्छामः। तत्र पुनः अग्रिमम् उदाहरणमस्ति एषका एषिका इति उदाहरणद्वयम्। तत्र एतत् शब्दात् तत्र किं भवति? अगच् भवति। एतत् इति शब्दः अस्ति। एतत् इति शब्दस्मात् अगच् भवति चेत्, अगच् अव्ययसर्वनाम्नाम् अगच् प्राक्तेः इति अगच् भवति चेत् तत्र किं भवति? एतकत् इति भवति खलु। एतकद् इति भवति। अगच् प्रत्ययः भवति चेत् एतकत् इति भवति। एतकत् इति शब्दात् सुप्रत्ययः भवति। एवम् एतकत् इति शब्दः, तस्मात् सुप्रत्ययः भवति। तत्र वयं जानीमः त्यदादीनामः इति सूत्रेण तत्र अत्वं भवति। त्यदादीनाम इति तत्र दकारस्य स्थाने अकारः भवति। एतत् सर्वं वस्तुतः पूर्वपठितविषयः। अहं न जानामि भवन्तः सर्वे पठितवन्तः वा इति अहं न जानामि। तत्र एवं भवति, त्यदादीनामः इति सूत्रेण तत्र एवम् अकारः भवति। पररूप एकादेशः भवति। एतक इति भवति, सु भवति। तत्र ततोः सावनन्तयोः इति तत्र किं भवति? तत्र तकारस्य स्थाने सकारः भवति। ततोः सावनन्द्ययोः इति सूत्रेण अहं पूर्णप्रक्रिया भवन्तः द्रष्टुं शक्नुवन्ति, सर्वनामप्रकरणे अस्ति। केवलम् अहं शब्दनिष्पत्तिं दर्शयामि। केवलं ए स
तकारस्य स्थाने तदोः सावनन्द्ययोः इति नियमः। तस्य अनुसारम् अत्र ये स क इति भवति सुप्रत्ययः, एषक इति भवति सुप्रत्ययस्य इदानीम् आवश्यकता टाप् भवति खलु तत्र अग्रे एषक इति सकारस्य षकारादेशः एषक इति भवति तस्मात् टाप् आ तर्हि एषक इति भवति एषक इति अस्ति। एवम् एवम् अस्माकं पुरतः यः शब्दः अस्ति सः शब्दः एषका इति शब्दस्य व्युत्पत्ति एवं भवति। अर्थात् एतत् इति शब्दः तस्मात् अकच् भवति अव्यय सर्वनाम्नाम् अकच् प्राक्तेः एष एव एषकः। तत्र अर्थे भेदः नास्ति, स्वार्थे अस्ति। एष एव एषः एषकः समानार्थः, एषा एषका समानार्थे अस्ति, तत्र अर्थभेदः नास्ति। तर्हि एषका इति भवति। अत्र एतद् अस्य उदाहरणं। तत्र किमस्ति एषका इत्यत्र तत्र किं भवति एषका इति षकार उत्तर अकारः कात् पूर्वस्य अकारस्य किं भवति तत्र विकल्पेन इत्थं भवति। अनेन सूत्रेण विकल्पेन इत्थे वस्त्रैषा जाज्ञाद्वा स्वा नञ् पूर्वाणामपि इति सूत्रेण तत्र विकल्पेन इत्वे वैकल्पिके इत्वे एषिका इति भवति। एषिका तस्मात् सुप्रत्ययस्य पुनः तत्र हल्ङ्यादिलोपे तत्र एषका इत्यपि वैकल्पिकमस्ति इति कृत्वा एषका इत्यपि रूपमस्ति, एषिका इत्यपि रूपमस्ति। इति रूपद्वयं भवति। इति सूत्रस्य एष इति शब्दस्य उदाहरणं। तत्र आचार्यः अपरमेकं विषयं वदति। तत्र एतत् शब्दस्य एतिके यदा एतस्य एषिका एषका इति प्रथमा एकवचने भवति तस्य सिद्धरूपं कथं भवति? एषका इति प्रथमा एकवचने एव भवति एव। पुनः द्विवचने एतिके इति अस्ति, बहुवचने एतिकाः इति सन्ति। एतस्य किमस्ति पश्यतु। अत्र एतिके एतिकाः इति तत्र किमस्ति तत्र षकारः नास्ति, षकारादेशः न भवति। तत्र तु एतत् शब्दस्य तकारः एव भवति। तर्हि तत्रापि एवं वैकल्पिकं रूपं भवति वा इति प्रश्नः। यदा एतका एतके एतकाः एतिके एतिकाः इति तत्रापि यदा एषका एषिका इव वैकल्पिकं भवति वा इति प्रश्नः। तर्हि आचार्यः तत्र तस्य कृते विवरणं करोति। कृतषत्वनिर्देशात् सूत्रे कथं प्रयोगः कृतः अस्ति? तत्र सूत्रे एष इति कृतषत्वस्यैव प्रयोगः अस्ति, न तु एतत् इति शब्दस्य एत इति प्रयोगः नास्ति। सूत्रं कथमस्ति? सूत्रे वस्त्रैषा अत्र एष इति प्रयोगः, तत्र षत्वनिर्देशः अस्ति। यदि तकार उत्तर अकारस्यापि इकारः भवति स्म तर्हि आचार्यः तत्र षत्वनिर्देशं न करोति स्म। तत्र किं करोति स्म? वस्त्रैता इति करोति स्म। वस्त्रैता कारण शब्दः मूलशब्दः तु एतत् शब्दः न, तर्हि एत इति पर्याप्तम्। तर्हि मूलशब्दः एत इति अस्ति, तस्य केवलं प्रथमा एकवचने एव एषः इति भवति, एषका इति भवति। वयं जानीमः एषः एतौ एते, वयं जानीमः कारणम् एषा एते एताः। तत्र षकारनिर्देशः केवलं प्रथमा एकवचने एव भवति, अन्यत्र तु न भवति। तस्मात् आचार्यस्य षत्वप्रयोगेण कृतषत्वनिर्देशात् कुत्र अन्येषु वचनेषु न भवति, अन्येषु विभक्तिषु न भवति। न इह विकल्पः। तत्र द्विवचनम् एतिके तत्र नित्यम् इत्थम्, एतिकाः तस्य बहुवचनं तत्रापि नित्यम् इत्थम् इति
तावदेव अत्र उक्त्वा अन्येषां शब्दानां वयं उदाहरणानि सन्ति, तानि उदाहरणानि श्वः पश्यामः। इति अद्य किञ्चित् दीर्घं विवरणात्मकः वर्गः, प्रक्रियात्मकः वर्गः बहु न्यूनः जातः। भवन्तः अनन्तरं सम्यक् तत्र बालमनोरमामपि एकवारं दृष्ट्वा तद् पुनः तस्य किं वदामः तत्र इतोपि एकवारं तस्य किं भवति अवगमनं भवेत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु। धन्यवादः। पुनर्मिलामः। धन्यवाद महोदय।